नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः कर्मयोगमिति तृतीय अध्यायात् समुद्धृतः पञ्चविंशतितमः श्लोकः अहमत्र पठामि। सक्ता कर्मण्यविद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम्। अथ श्लोकस्य पदच्छेदः। सक्ताः कर्मणि अविद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वान् तथा असक्तः चिकीर्षुः लोकसङ्ग्रहम्। अनन्तरं श्लोकस्य अन्वयः के भारत अविद्वांसः कर्मणि सक्ताः यथा कुर्वन्ति तथा विद्वान् असक्तः लोकसङ्ग्रहं चिकीर्षुः कुर्यात्। अन्ते श्लोकस्य सारांशश्च अज्ञानिनः येन प्रकारेण स्वकर्मणाम् आसक्ताः भूत्वा प्रवर्तन्ते तेनैव प्रकारेण विदुषा अनासक्तेन लोकोपकारार्थं कर्म करणीयम् इति एव भगवान् कृष्णः अर्जुनं प्रति उपदिशति। धन्यवादः।